वैद्यनादाष्टकं श्रीरामसौमित्रीजटायुर्वेद षडाननादित्यकुजार्चिताय श्रीनीलकण्ठाय धयामयाय श्रीवैद्यनाथाय नमः शिवाय गङ्गाप्रवाहेन्दुजटाधराय त्रिलोचनाय स्मरकालहन्त्रे समस्तदेवैरभिपूजिताय श्रीवैद्यनाथाय नमः शिवाय भक्तः प्रियाय त्रिपुरान्तकाय विनाकिने दुष्टहराय प्रत्यक्षलीलाय मनुष्यलोके श्रीवैद्यनाधाय नमः शिवाय प्रभूतवाताधिसमस्तरोग मुनिवन्दिताय प्रभाकरेन्दवग्निभिलोचनाय श्रीवैद्यनाधाय नमः शिवाय वाक् वाक्स्रोत्रनेत्राङ्घ्रिसुखप्रधाय कुष्ठाधिसर्वोन्नतरोगहन्त्रे श्रीवैद्यनाथाय नमः शिवाय वेदान्तवेद्याय जगन्मयाय योगीश्वरध्येयपदाम्बुजाय त्रिमूर्तिरूपाय सहस्रनाम्ने श्रीवैद्यनाधाय नमः शिवाय स्वतीर्थमृद्भस्मभृताङ्गभाजां पिसा चतुःकार्तिभयापहाय आत्मस्वरूपाय शरीरभाजा श्रीवैद्यनाधाय नमः शिवाय श्रीनीलकण्ठाय वृषध्वजाय स्कृत्क्रन्थवस्माद्यभिशोभिताय सुपुत्रधारादिसुभाग्यधाय श्रीवैद्यनादाय नमः शिवाय बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणम् इति श्रीवैद्यनादाष्टकं सम्पूर्णम् वैद्यनादाष्टकम् ప్రతిరోజు మూడు సార్లు చదివితే ఎటువంటి రోగాలనైనా కూడా హరింపజేస్తుంది ఎట్ ఎంత పెద్ద రోగాల నుంచి అయినా కూడా మనల్ని కాపాడుతాడు శివుడు అని దీని ఫలస్థుతి సో మీరు కూడా రోజుకు మూడు సార్లు ఇది చదువుకొని శివుడి కృక్కు పాత్రలు అవుతారని అనుకుంటున్నాను థ్యాంక్ యూ